ओम श्री परमात्मने नमः। अथ गीताध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन कृतितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ततामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे, नमोऽस्तु पुल्लारविन्दायतपत्रनेत्र, येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं विष्णु वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णक घोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्यतः कैशवः। पाराशर्यवशः सरोजममलं कीर्तातकं नानाज्ञानकेसरं हरिकथा सम्बोधनापोदितं लोके षड्जन षट्पदैरहरहः पेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमलप्रध्वंसिनी श्रेयसे। ऊहं करोति वाचालं सङ्केतगिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतमान् विष्णुपदमाप्नोति शोकातिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्निः पापानि पूर्वजन्मकृतानि च। मलर्निर्मोसनं पुंसां जलस्नानं दिने दिने संकृत्गीताम्बसि स्नानं संसारमलनाशनं। गीतासु गीता कर्तव्य किमन्यै शास्त्रविस्त्रैः या स्वयं पद्मनाभस्य मुखपद्मात् विनिसृता भारतामृतसर्वस्वं विष्णोर्वक्त्रात् विनिसृतम्। गीता गन्धोदकं वीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदद्गावः दोक्ता गोपालनन्दनः पार्थो वत्ससुधीर्भोक्ता दुग्धं गीतामृतं महति। एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव। एको मन्त्रस्य नामानि यानि कर्माप्येकन्दस्य देवस्य देव। शान्ताहारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैशाङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थितकदेन मनसा पश्यन्ति योगिनः यस्य अन्धात्मविनिर्सुरासुरगणाः देवाय तस्मै नमः। ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुजुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा
आचार्यमुखसंगम्य राजा वत्सनमब्रवीत् ऐषैदां पाण्डुपुत्राणाम् आचार्यमहदिञ्चमुं यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुन समायुतिः युतानो विराडश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजश्च शैत्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये दानिबोधद्विजोत्तम नायका मम सैन्यस्य सैन्यार्थं तान् प्रवीरिते भवान् भीष्मश्च कर्णश्च कृपश्च समुदिञ्जय अश्वत्थामा विकर्णश्च तथैव च अन्ये च बहवः शूराः मदत्ते त्यक्तजीविताः नानाशास्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं ततस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्रितमेतेषां बलं भीमाशिरक्षितम् अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरुवृत्तपितामहः सिंहनादः विनद्योश्चैः शङ्खं दद्मो प्रदाभवान् ततः शङ्खाच्च भैर्यश्च नखकोमुखः सहसैवाप्यहन्यन्त स सप्तस्तु मूलोऽभवत् ततः शैवदैर्युक्ते महदिष्यन्तने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खो पृथक्मधुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दत्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासाः शिखण्डी च महारथः दृष्टद्युम्नो विराडश्च सात्यकिश्चाभिराजिताः त्रिपदो त्रिपदेयाश्च सर्वशः पृथिवीपते सौभद्रस्य महाबाहुः सङ्गान् दद्मुः पृथक् पृथक् सघोषो दार्ढराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अहव्यवधिस्थितान् दृष्ट्वा दार्ढराष्ट्रान् अभिध्वजः प्रवृत्ते शस्त्रसंवादे तनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेक्षुत यावदेतान्निरीक्षेकं योद्धुकामानवस्थितान् कैर्मर्यासह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेशेऽहं ययेत्रे समागताः दार्ढराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियश्रीशवः सञ्जय उवाच एवमुक्ता ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोण प्रमुदः सर्वेषां च महीषिताम् उवाच पार्थ परिषैदान् समावेदान् कुरूनिति तत्र पश्यस्थितान् पार्थः पितॄनत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखिंस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टाः विषीतन्नितमब्रवीत् अर्जुन उवाच दृष्ट्वेमं सजनं कृष्ण ईर्ष्णुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशिष्यति देवदुश्च शरीरे मे
रोमहर्षश्च जायते काण्डीवं संसदे हस्तात् तत्सैव परदह्यते न च शक्नोम्यवस्तादुं ब्रवतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स जनमाहवे काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगै जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यपितरपुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनः स्थिताः एतान्तहन्तुमिच्छामि क्रतोऽपि मधुसूदन अभित्रलोक्यै राज्यस्य हेतो किं महीकृते निहत्य दातराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेव आश्रयेत स्म पापमेवाश्रयेत स्मान् हत्वादानाततायिनः तस्मान्नार्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यत्यप्येतेन पश्यन्ति लोभोपगतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पादकं कथन्न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यत्जनार्दन कुलक्षये प्रणक्षन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽपि भवत्युत अधर्मापि भवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाष्णेय जायते वर्णसङ्करः शङ्करो नरकायैव कुलज्ञानां कुलस्य च वदन्ति पितरो ह्येषां लुप्तपिण्डोदहक्रियाः दोषैरेकैः कुलज्ञानां वर्णसङ्कारकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्य नुशुश्रुमम् अहो भगवद्भावं कर्तुं व्यवसिता वयं यत्राद्य सुखलोभेन हन्तुं स्वजनमुच्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रप्राणयः दार्धराशारणे हन्युः धन्मे क्षेमधरं भवेत् सञ्जय उवाच एवमुक्ताजनः सङ्गे ततोपस्थविवाविशत् विसृज्य शशरं चापं संविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः।